श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं एकोनत्रिंशः सर्गः। शुकेन तु समादिष्टान् दृष्ट्वा स हर्यूतपान् लक्ष्मणं च महावीर्यं भुजं रामस्य दक्षिणं समीपस्थं च रामस्य भ्रातरं च विभीषणं सर्ववानरराजं च सुग्रीवं भीमविक्रमम् अङ्गदं चापि बलिनं वज्रहस्तात्मजात्मजं हनुमन्तं च विक्रान्तं जाम्बवन्तं च दुर्जयम् सुपेनं च कुमुदं नीलं नलं च प्लवगर्षभं गजं गवाक्षं शरभं मैन्दं च द्विविधं तथा किञ्चिदा विग्रहृदयो जातक्रोधश्च रावणः भत्स्यमायामासतौ वीरौ कथान्ते शुकसारणौ अधो मुखौ तौ प्रणतावब्रवीत् शुकसारणो रोषगद्गदया वाचा संरब्धं परुषं तथा न तावत्सदृशं नाम सचिवैरुपजीविभिः विप्रियं नृपदेर्वृत्तं वक्तुं निग्रहे प्रग्रहे प्रभोः रिपूनां प्रतिकूलानां युद्धार्थमभिवर्ततां उभाभ्यां सदृशं नाम वक्तुमप्रस्तवे स्तवम् आचार्यो गुरवो वृद्धा वृतावां पर्युपासिताः सारं यद्राजशास्त्राणाम् अनुजीव्यं न गृह्यते गृहीतो वा न विज्ञातो भारो अज्ञानस्य बाह्यते ईदृशै सचिवैर्युक्तो सुखैर्दृष्ट्या धराम्यहम् किं नु मृत्योर्भयं नास्ति मां वक्तुं परुषं वचः यस्य मे शासतो जिह्वा प्रयच्छति शुभाशुभम् अच्छेव दहनं स्पृष्ट्वा वने तिष्ठन्ति पादपाः राजदण्डपरामृष्टास्तिष्ठन्ते नापराधिनः हन्यामहं त्विमौ पापौ शत्रुपक्षप्रशंसिनौ यदि पूर्वोपकारैर्मे क्रोधो न मृदुतां व्रजेत् अपद्वं सतदश्यद्वं सन्निकर्षादितो मम नहि वां हन्तुमिच्छामि स्मराभ्युपकृतानि तवां हतावेव कृतज्ञौ वा द्वौ यदि स्नेहपराङ्मुखौ एवमुक्त्वा तु सव्रीडौ तौ दृष्ट्वा शुकसारणौ रावणं जयशब्देन प्रतिनन्द्याभिन निस्तृतौ अब्रवीत् च दशग्रीवः समीपस्थं महोदरम् उपस्थापय मे शीघ्रं चारणीति निशाचरः महोदरस्ततोक्तस्तु शीघ्रमाज्ञापय आज्ञापयन् चरान् ततश्चारा सन्त्वरिता प्राप्ता पार्थिव शासनात् उपस्थिता प्राञ्जलयो वर्धयित्वा जप जयाशिषः तानब्रवीततो वाक्यं रावणो राक्षसाधिपः चरान् प्रत्यायिकान् शूरान् धीरान् विगतसाध्वसान् इतो गच्छत रामस्य व्यवसायं परीक्षितुं मन्त्रेष्वभ्यन्तरायेस्य प्रीत्या तेन समागताः कथं स्वपिति जागर्ति किमद्य च करिष्यति विज्ञाय निपुणं सर्वम् आगन्तव्यम् अशेषतः चारेण विदितशत्रुः पण्डितैर्वसुधाधिपैः युद्धे स्वल्पेन यत्नेन समासाद्य निरस्यते चारास्तु ते तथेत्युक्त्वा प्रहृष्टा राक्षसेश्वरं शार्दूल मग्रतः कृत्वा ततश्चक्रुप्रदक्षिणं ततस्तं तु महात्मानं चाराराक्षससत्तमं कृत्वा प्रदक्षिणं जग्मुर्यत्र रामः स लक्ष्मणः ते सुवे
शैलस्य शैलस्य समीपे रामलक्ष्मणौ प्रयच्छन्न ददृशुर्गत्वा ससुग्रीव विभीषणौ प्रेक्षमाणाश्चमूं तां च बभूवुर्भय विह्वलाः ते तु धर्मात्मना दृष्टा राक्षसेन्द्रेण राक्षसाः विभीषणेन तत्रस्ता निगृहीता यदृच्छया शार्दूलो ग्राहितस्वेकः पापोऽस्यमिति राक्षसः मोक्षितस्सोऽपि रामेण वध्यमानप्लवङ्गमैः अनृशंसेन रामेण मोक्षिता राक्षसाः परे वानरैरर्दिदास्ते तु विक्रान्तैर्लघुविक्रमैः पुनर्लङ्कामनुप्राप्ताः श्वसन्तो नष्टचेतसः ततो दशग्रीवमुपस्थितास्ते चारा बहिर्नित्यचरा निशाचराः गिरे सुवेलस्य समीपवासिनं न्यवेदयन् रामबलं महाबलाः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे एकोनत्रिंशः सर्गः।